ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಷಷ್ಠಿ. ಈ ಷಷ್ಠಿಯ ವಿಶೇಷತೆ ಅಂದ್ರೆ ಇವತ್ತು ಷಷ್ಠಿಯ ದಿನ ಶುಭ ನಕ್ಷತ್ರವಾದ ಶ್ರವಣ ನಕ್ಷತ್ರ ಬಂದಿದೆ. ಜೊತೆಗೆ ಇವತ್ತು ಸಾಧ್ಯ ಯೋಗವೂ ಇದೆ. ಈ ರೀತಿಯ ಷಷ್ಠಿ ಸಂವತ್ಸರದಲ್ಲಿ 2 ಅಥವಾ 3 ಬಾರಿ ಮಾತ್ರ ಬರ್ತದೆ. ಈ ವಿಶೇಷ ಷಷ್ಠಿಯಂದು ನಾವು ಶ್ರೀ ಶರವಣ ಭವದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಶರವಣ ಭವ ಅನ್ನುವುದು ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಹೆಸರು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರನ್ನು ನೆನಪಿಸಿಕೊಂಡು ಕೇಳಿದ್ರೆ ಅಥವಾ ಜಪಿಸಿದ್ರೆ ಅಸಂಭವ ಅನ್ನಿಸುವುದು ಕೂಡ ಸಂಭವವಾಗುತ್ತದೆ. ಮಂಗಳಕರ ಫಲಗಳು ದೊರೆಯುತ್ತವೆ. ನಾಗದೋಷಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ. ಅಷ್ಟೈಶ್ವರ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಕೆಲಸ ಪೂರ್ತಿ ಆಗ್ತಾ ಆಗ್ತಾ ನಿಂತು ಹೋಗಿದ್ರೆ ಈ ಮಂತ್ರದಿಂದ ಈ ಸಮಸ್ಯೆಯೂ ಬಗೆಹರಿಯುತ್ತದೆ. ಮಾನಸಿಕ ಒತ್ತಡ ಕಡಿಮೆಯಾಗುತ್ತದೆ. ಅಭಯದ ವರದಾನ ದೊರೆಯುತ್ತದೆ. ಶರೀರಕ್ಕೆ ಬಲ ದೊರೆಯುತ್ತದೆ. ಅಪಕೀರ್ತಿ ದೂರವಾಗುತ್ತದೆ. ಜನಬಲ ಮತ್ತು ಧನಬಲ ದೊರೆಯುತ್ತದೆ. ದುಷ್ಟಶಕ್ತಿಗಳು ಶಾಶ್ವತವಾಗಿ ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಉತ್ತರೋತ್ತರ ಅಭಿವೃದ್ಧಿ ದೊರೆಯುತ್ತದೆ. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಮತ್ತು ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿ. ಇವತ್ತು ಈ ಎರಡು ಕೆಲಸಗಳನ್ನು ಮಾಡಿದ್ರೆ ತುಂಬಾ ಬೇಗ ಫಲ ಸಿಗ್ತದೆ. ಮೊದಲನೇ ಕೆಲಸ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರಿಗೆ ಗಂಧ ಮತ್ತು ಅರಶಿನವನ್ನು ಹಚ್ಚುವುದು. ಎರಡನೇದು ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರಿಗೆ ಸಂಪಿಗೆ ಹೂವನ್ನು ಇಡಿ. ಸಂಪಿಗೆ ಹೂವು ಸಿಗದಿದ್ದರೆ ಬೇರೆ ಯಾವುದಾದರೂ ಸುಗಂಧಭರಿತ ಹೂವನ್ನು ಇಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇವರಲ್ಲಿ ಯಾರು ದತ್ತಾತ್ರೇಯ ಗುರುಗಳ ಅವತಾರ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ಶ್ರೀಪಾದವಲ್ಲಭರು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮಧುಸೂದನ್ ಎನ್. ಮಧುಸೂದನ್ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಈ ಮಂತ್ರದಲ್ಲಿ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರನ್ನು ಯಾವ ಹೆಸರಿನಿಂದ ಕರೆಯಲಾಗಿದೆ? ಎ ಗುಹ, ಬಿ ಕಾರ್ತಿಕೇಯ, ಸಿ ಶರವಣಭವ, ಡಿ ನಾಗರಾಜ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಷಷ್ಠಿ ವಿಶೇಷ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಶರವಣ ಭವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ವರಾಯ ವರ್ಣಾಶ್ರಮರಕ್ಷಕಾಯ ವರತ್ರಿಶೂಲಾಭಯಮण्डिताय वलारिकन्या सुकृतालयाय वकाररूपाय नमो गुहाय। वराय वर्णाश्रमरक्षकाय वरत्रिशूलाभयमण्डिताय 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 वलारिकन्या सुकृतालयाय वकाररूपाय नमो गुहाय। वराय वर्णाश्रमरक्षकाय वरत्रिशूलाभयमण्डिताय। वलारिकन्या सुकृतालयाय वकाररूपाय नमो गुहाय। वराय वर्णाश्रमरक्षकाय वरत्रिशूलाभयमण्डिताय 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 वलारिकन्या सुकृतालयाय वकाररूपाय नमो गुहाय।